हरिः ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 29तमदिनम्। द्वितीयाध्यायस्य 35तमश्लोकः। भयात् रणादु परतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। अत्र पदच्छेदः। भयात् रणात् उपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। तत्र भयात् रणात् पुनः रणाद् उपरतम् उभयत्रापि तकारस्य तकारादेशः जष्टुवसन्तिः। उपरतं मंस्यन्ते अनुस्वारादेशः, पुनः त्वां महारथाः अनुस्वारादेशः, येषां च पुनः त्वं बहुमतः तत्रापि अनुस्वारादेशः। बहुमतो भूत्वा तत्र विसर्गस्य उत्वे गुणादेशे पुनः गुणादेशः, अनन्तरं यास्यसि लाघवम्। अस्तु, अत्र पदपरिचयः। अत्र भयात् ज्ञायते भीत्या इति अर्थः, पुनः रणात् युद्धात्, उपरतं विरामः इत्युक्ते विरामं प्राप्तवन्तम् इति उपरतं द्वितीयाविभक्तिः अत्र। अतः पुनः मंस्यन्ते चिन्तयिष्यन्ति, पुनः त्वां महारथाः, महारथाः भीष्मद्रोणादयः तथा अन्ये अपि, पुनः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। अत्र बहुमतः, अत्र बहुभिः मतः इति बहुमतः, बहुभिः सम्मानितः इति तत्र भावना। पुनः यास्यसि लाघवम्, अत्र बहुमतः इति बहुभिः गौरवं प्राप्तवान् इति बहुमतः, पुनः लाघवं नाम अगौरवं प्राप्स्यसि इति यास्यति लाघवम्। अस्तु, अग्रे अन्वयः। येषां त्वं बहुमतः भूत्वा लाघवं यास्यति। there's a typo. Okay, यास्यति। अत्र येषां चिन्तने त्वं बहुमतः आसीत् अथवा अस्ति, तादृशः त्वं बहुमतः भूत्वा तादृशः त्वं लाघवं यास्यति, अगौरवं प्राप्स्यति इति तत्र उच्यते। पुनः तत्र तादृशाः, अत्र केषां चिन्तनेन इत्युक्ते तत्र महारथाः इति तत्र अध्याहार तत्र अन्वयः भवति। येषां बुद्धौ त्वं गौरवान् आसीत् अथवा बहुमतः आसीत्, तेषां पुरतः एव भवान् लाघवं यास्यति इति तत्र तात्पर्यं। पुनः महारथाः, ते महारथाः किं चिन्तयन्ति? महारथाः मंस्यन्ते, चिन्तयिष्यन्ति। किम् इति चिन्तयिष्यन्ति? त्वं भयात् अस्मात् युद्धक्षेत्रात् पलायनं कृतवान् इति ते मंस्यन्ते। महारथाः त्वां भयात् रणात् उपरतं, अत्र उपरतं मंस्यन्ते, सो त्वं पलायनं कृतवान् इति ते चिन्तयिष्यन्ति इति तत्र अर्थः। सरलः एव अर्थः अत्रापि। इत्युक्ते अत्र यैः त्वं श्रेष्ठः इति चिन्तितं, ते एव अग्रे पुनः त्वं भीत्या पलायनं कृतवान् इति ते एव चिन्तयिष्यन्ति अग्रे, अतः तव अगौरवं भवति इति तत्र अर्थः। अत्र यैः नाम अत्र भीष्मेण वा अथवा द्रोणेन वा तथा दुर्योधनेन वा कर्णेन वा तथा अन्ये ये सन्ति तत्र, तैः सर्वैः अपि तत्र
एषः श्रेष्ठः इति मन्यते, इत्युक्ते युद्धवीरः अस्ति इति मन्यते। इदानीं यदि पलायनं करोति चेत् भवतः अगौरवमेव भवति इति तत्र अर्थः। अत्र अग्रे पुनः शाङ्करभाष्यं पश्यामः चेत् भयात्, कर्णादिभ्यः भयात्, अत्र कर्ण इत्यादिभ्यः भयात्, रणात् युद्धात्, उपरतं निवृत्तं, मंस्यन्ते चिन्तयिष्यन्ति न कृपया इति, त्वां महारथाः दुर्योधनप्रभृतयः। सो दुर्योधनप्रभृतयः किं चिन्तयिष्यन्ति? भवान् कर्णादिभ्यः शूरादिभ्यः भवान् भीत्या युद्धात् निवृत्तः इति ते चिन्तयिष्यन्ति। तदपि कृपया इति न, इत्युक्ते कार्पण्येन तत्र भवता निवृत्तम् इति ते न चिन्तयन्ति। इत्युक्ते युद्धं किम् एतत् सर्वं ते न जानन्ति, यत् भवता पूर्वं प्रथमाध्याये उक्तं तत्सर्वं ते न जानन्ति। ते केवलं भवान् भीत्या पलायनं कृतवान् इत्येव ते वदिष्यन्ति। अतः कृपया निवृत्तवान् इति ते न चिन्तयिष्यन्ति इति तत्र तात्पर्यम्। पुनः येषां च त्वं दुर्योधनादीनां बहुमतः, नाम बहुभिः गुणैः युक्तः इत्येव मतः, बहुमतः, तादृशः बहुमतः भूत्वा त्वं पुनः यास्यसि लाघवं लघुभावं, सो पुनः अगौरवं यास्यसि इति तत्र भावना। Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you are interested, you can also join these live sessions using the link given in the description. If you like, you can also share this video with others and subscribe to this channel. धन्यवादः। वयं पुनः मिलिष्यामः।